वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्याहरामि अहं प्रोफेसर किशोर चंद्र पाढ़ी। इदं त्रयोदशपत्रं पाठ्यग्रंथो भवति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरस्य कारकप्रकरणस्य सूत्रचतुष्टयम् आधृत्य विचारः प्रचलति। पाठस्य मुख्यांशाः एवं भवन्ति। सूत्रे विभक्ते पद उपादानं व्यर्थम् इति शंका। त्रितय उपादाने अस्य सूत्रस्य प्रवृत्तिः। शक्ति द्वयोर्मध्ये व्याख्यान प्रकारः। शक्ति कारकम् इति पक्षे भाष्य प्रमाणम्। ऐश्वर्ये तु स्वस्वामिभ्यां पर्यायेण सप्तमी। नक्षत्रे लुपि सूत्रे लुप ग्रहणस्य प्रयोजनम्। अधिकरण पद अनुवर्तनस्य फलम्। आदौ पंचमी विभक्ते इति सूत्रं समाश्रित्य व्याख्यानं क्रियते। उपक्रमः निर्धार्यमाण निर्धारण अवध्योः यत्र अभेद संबंधो वर्तते तत्र यतश्च निर्धारणम् इति सूत्रेण षष्ठी सप्तम्योः विधानं भवति। यथा नृणां नृषु वा द्विजः श्रेष्ठः इति। अत्र नृसमुदायस्य निर्धार्यमाणेन ब्राह्मणेन साकं नरत्वधर्मतया अभेदो विद्यते। यत्र निर्धार्यमाण निर्धारण अवध्योः भेद संबंधः तदा निर्धारण अवधिवाचकात् प्रातिपदिकात् पंचमी विभक्ते इति सूत्रेण पंचमी विभक्ति भवति। सूत्रार्थः विवेच्यते। पंचमी प्रथमान्तं पदं विभक्ते सप्तम्यन्तं पदं यतश्च निर्धारणम् इति संपूर्णं सूत्रम् अनुवर्तते। विभक्तं विभागः यज धातुः नपुंसके भावे अर्थे अक्त प्रत्ययः भेदः इति अर्थः। निर्धार्यमाणस्य यत्र भेद प्रतीतिः तत्र पंचमी विधीयते इति सूत्रार्थः। सूत्रे विभक्ते इति पद उपादानं व्यर्थम् इति शंका। निर्धार्यमाणः व्याप्यः निर्धार्यमाण अवधिः व्यापकः। इत्थं व्याप्य व्यापक भावे परस्पर भेदः स्वतः सिद्धः। अतः भेदार्थ बोधनाय सूत्रे विभक्ते इति पदोपात्तं व्यर्थम् इति शंका। अत्र समाधानं क्रियते। सूत्रे विभक्ते पदोपदेशं व्यर्थीभूय ज्ञापयति यत् यत्र निर्धार्यमाण निर्धार्यमाण अवध्योः भेद एव प्रतीयते एवं च कथंचित् अभेद प्रतिपादनं न संभवति तत्रैव पंचमी विभक्ते इति सूत्रस्य प्रवृत्तिर्भवति। अतएव यत्र भेद एव न तु केनापि उपात्तरूपेण अभेदः तत्रैव प्रवृत्ति इति लघुशब्देन्दुशेखरे नागेशेन उक्तम्। अतः नृसमुदाय ब्राह्मणयोः मध्ये ब्राह्मणत्वधर्मतया भेदः सिद्धः। किन्तु निर्धार्यमाण अवधिः नृसमुदायः निर्धार्यमाणः ब्राह्मणः अनयोः नरत्वधर्मतया अभेद प्रतिपादनं संभवति
अतः नृणां नृषु वा ब्राह्मणः श्रेष्ठः इत्यत्र पंचमी विभक्ते इति सूत्रस्य प्रवृत्तिर्न भवति। अत्र सूत्रे पंचमी अर्थो निर्धारण विषयत्व रूप एव। अधुना सूत्रस्य उदाहरणं प्रस्तूयते। माथुराः पाटलिपुत्रकेभ्यो आढ्यतराः इति। अत्र माथुराः निर्धार्यमाणः, पाटलिपुत्रकः निर्धारण अवधिः। उभयोः भिन्नत्वात् भेद संबंधो अस्ति। माथुराः भिन्नः, पाटलिपुत्रकः भिन्नः, अतः अत्र भेद संबंधः। पाटलिपुत्रक अवधि निर्धारण विषया माथुरा आढ्यतरा इत्यर्थः। अतः पंचमी विभक्ते इति सूत्रेण निर्धारण अवधिवाचकात् प्रातिपदिकात् पाटलिपुत्रक शब्दात् पंचमी विधीयते। तृतीय उपादाने पंचमी विभक्ते सूत्रस्य प्रवृत्ति इति विचार्यते। निरुक्त निर्धारण निरूपकवाचकः तदाश्रयवाचकः निरुक्त निर्धारण निरूपकवाचकः एतत् तृतीय उपादाने एव निर्धारणस्य प्रतीतेर्भवति। यस्मिन् निर्धार्यते यथा निर्धारण अवधिः, यश्च निर्धार्यते निर्धार्यमाणः। निर्धारण हेतुः पृथक्करण हेतुः एतेषां त्रयाणां विद्यमाने एव निर्धारणं प्रतीयते। अतएव पुरुषाणाम् उत्तमः पुरुषोत्तमः, नराणाम् उत्तमः नरोत्तमः इत्यत्र एतत् त्रितयस्य प्रतीत्यभावात् निर्धारण षष्ट्याः विधानं न संभवति। अतः न निर्धारणे इति सूत्रेणापि समास निषेधो न प्राप्नोति। पुरुषोत्तमः इत्यत्र कथं षष्ठी इति प्रश्नः आगच्छति। यदि पुरुषाणाम् उत्तमः इत्यत्र निर्धारणे षष्ठी न भवति तर्हि का षष्ठी स्यात् इति जिज्ञासायां कयटेन उक्तं यत् संबंध सामान्य षष्ठी विधीयते इति। अथवा उत्तमाः पुरुषस्त्वन्यः परमत्मा इति उदाहृतः इति गीतावचनेन उत्तमश्चासौ पुरुष इति विग्रहे कर्मधारय समासः स्वीकरणीयः। कर्मधारय समासे उत्तम शब्दस्य पूर्वनिपातः स्यात् इति चिंता न करणीया। यतः पूर्वनिपात प्रकरणस्य अनित्यत्वं वैयाकरणे ही स्वीक्रियते। अथवा अस्य राजदन्तादिगणे पाठं स्वीकृत्य राजदन्तादिषु परम् इति सूत्रेण पुरुषपदस्य पूर्वप्रयोगः स्यात्। अतएव कर्मधारय समास स्वीकारेपि पुरुषोत्तमः इति पदं निष्पन्नं स्यात्। पंचमी विभक्ते इति सूत्रं व्याख्यातम्। अधुना अस्य सूत्रस्य पाठ्यांशस्य सारः उपस्थाप्यते। यदा निर्धार्यमाण निर्धारण अवध्योः भेद संबंधः तदा पंचमी विभक्तिः। यदा निर्धार्यमाण निर्धारण अवध्योः अभेद संबंधः तदा षष्ठी सप्तम्यौ स्तः। सूत्रे
निर्धारण विषयत्व रूप एव पंचम्यर्थ। निर्धारण अवधिवाचकात् प्रातिपदिकात् पंचमी विधीयते अनेन सूत्रेण। पुरुषाणाम उत्तमः इत्यत्र संबंध सामान्ये षष्ठी न तो निर्धारणे षष्ठी। द्वितीयं सूत्रं भवति सप्तमी पंचम्यौ कारक मध्ये। अधुना एतत् सूत्रम् अवलम्ब्य विचारः प्रस्तूयते। आदौ उपक्रमः। विधिसूत्रमिदम् अनेन सूत्रेण सप्तमी पंचम्यौ विधीयेते। अत्र सूत्रे कारकपदेन शक्तिः कारकम् इति पक्षः समाश्रितः। भाष्येऽपि शक्तिः कारकम् शक्तिमत् कारकम् इति स्वीकृतम्। भूषणसारेऽपि सुवर्थ प्रकरणे उक्तं यत् आश्रयो अवधिरुद्देशं संबंधः शक्तिरेव वा। शक्ति शक्तिमतोः अभेदः स्वीकृतः। षष्ठी अपवादभूतम् इदं सप्तमी पंचम्यौ कारक मध्ये इति सूत्रम्। अधुना सूत्रार्थः उपस्थाप्यते। सप्तमी च पंचमी च तयोः इतरेतरयोगद्वन्द्वे सप्तमी पंचम्यौ कारकयोः मध्यम कारकमध्यम तस्मिन् कारकमध्ये मध्यस्य अवधिद्वय सापेक्षत्वेन द्विवचनान्ततया विग्रह भवति। सप्तमी पंचम्यौ प्रथमान्तं पदम् कारकमध्ये सप्तम्यन्तं पदम् कालाध्वनरत्यन्त संयोगे इति सूत्रात् कालाध्वनः इति पदम् अनुवर्त्य पंचम्या विपरिणम्यते। एवं च शक्तिद्वयमध्ये यौ कालाध्वनौ ताभ्याम् एते स्तः इति सूत्रार्थः प्रतिपादितः दीक्षितेन। शक्तिद्वयमध्ये इति व्याख्यान प्रकारः प्रदर्श्यते। अधुना सूत्रे कारकमध्ये इति लिखितम् अस्ति, परन्तु सिद्धान्तकौमुद्यां वृत्तौ शक्तिद्वयमध्ये इति उक्तम्। कर्तृरूपस्य कारकस्य ऐक्यात् भेद निबंधन मध्य व्यपदेशो न संभवति। अतएव शक्तिद्वयमध्ये इति उक्तम्। शक्तिः कारकम् इति पक्षं समाश्रित्य एतादृशं व्याख्यानं विहितं दीक्षितेन। सा च शक्तिः क्रियाभेदेन भिन्ना भवति। यद्यपि अवधिमतोः साजात्य नियमात् कालाध्वनः कारकमध्ये न संभवतः, तथापि शक्तिपदेन तद आधार कालादिग्रहणात् न दोषः। अधुना सूत्रस्य उदाहरणं प्रस्तूयते। अद्य भुक्त्वा अयं द्वेः द्वेहात्वा भोक्ता इति। अत्र कर्तृशक्तिविशिष्टम् अयम् इति पदम्। एवं च कर्तृत्वशक्तिविशिष्टं भोक्ता इति पदम्। द्वयोः कारकशक्त्योः मध्ये वर्तमानं कालवाचकं द्व्यः प्रातिपदिकम्। यद्यपि भोजने प्रवर्तमानः कर्ता एक एव, तथापि कालभेदात् कर्तृत्वशक्तेः भेदः प्रतीयते। अतः कर्तुः शक्तिद्वयम् अस्ति। अद्य भोजने
विद्यमानस्य कर्तृत्वस्य दिनद्वयात् परं भोजने विद्यमानस्य कर्तृत्वस्य भेदात् कर्तुः शक्तिद्वयं स्वीक्रियते। अतः सप्तमी पंचम्यौ कारक मध्ये इति सूत्रेण द्व्यः प्रातिपदिकात् सप्तमी विभक्ति भवति, पंचमी अपि भवति। अतएव द्वेः द्वेहात् वा भुक्ता इति प्रयोगः भवति। अद्य भुक्त्वा अयं द्वे भुक्ता अथवा भुक्त्वा अयं द्वेहात् वा भुक्ता इति वाक्यद्वयं साधु। कर्तृशक्त्योः मध्ये अयं कालः इति दीक्षितेन उक्तम्। अस्य वाक्यस्य तात्पर्यं विवेच्यते। अद्य भुक्त्वा अयं द्वेः द्वेहात् वा भुक्ता इति उदाहरणे कर्ता एक एव। तत् कथं कारकयोः मध्ये कालः इति शंका आयाति। वस्तुतः अत्र शक्त्या स्वयं द्रव्यं कारकम् इति न स्वीक्रियते, परन्तु शक्तिरेव कारकम्। सा च शक्तिः कालभेदात् भिद्यतेव। अत्र शक्तित्वेन शक्तिद्वयस्य बोधः भवति, न तु द्वित्वेन बोधः। एका कर्तृत्वशक्तिः अद्य भुजेः साधनम्, अपरा द्वेः अतीते भुजेः। अतः कर्तृत्वशक्त्योः मध्ये अयं कालः इति दीक्षितेन सिद्धान्तकौमुद्याम् उक्तम्। कर्तृत्वकर्मत्वशक्त्योः मध्ये देशस्य उदाहरणम् उपस्थाप्यते। इहस्तो अयं क्रोश क्रोशाद् वा लक्ष्यं विध्येति। क्रोशे क्रोशाद् वा इति एकस्मिन् देशे स्थितः सन् लक्ष्यं विध्येति इत्यर्थः। अत्र वाक्ये अयं पदार्थगम्या कर्तृत्वशक्तिः लक्ष्यपदार्थगम्या कर्मत्वशक्तिः कर्तृत्वकर्मत्वशक्तिद्वयोः मध्यावधिः मार्गवाची क्रोशः। अतः सप्तमी पंचम्यौ कारक मध्ये इति सूत्रेण क्रोश शब्दात् पंचमी भवति, पक्षे सप्तमी च। अतः कर्तृत्व कर्मत्व शक्तियोः मध्ये अयं देशः इति दीक्षितेन उक्तम्। अत्र यथासंख्य सूत्रस्य प्रवृत्ति न भवति। कर्मत्व शक्तिः कर्तृत्व शक्तिरिति शक्तिद्वयं वर्तते। सप्तमी पंचम्योः द्वयोः विधानं भवति। अतः यथासंख्यमनुदेश समानम् इति सूत्रस्य प्रवृत्ति स्यात् इति प्रश्नः उदेति। वस्तुतः अत्र सूत्रे स्वरितत्व निर्देशाभावात् यथासंख्य सूत्रस्य प्रवृत्तिर्न भवति। अतः कालवाचक शब्दात् देशवाचक शब्दात् पर्यायेण विभक्ति द्वयं विधीयते। अतः कालवाचक शब्दात् देशवाचक शब्दात् च पर्यायेण विभक्ति विधानं संभवति। शक्तिः कारकम् इति पक्षे भाष्य प्रमाणं प्रस्तूयते। सप्तमी पंचम्यौ कारक मध्ये इति सूत्रे भाष्ये क्रिया मध्ये इति वक्तव्यम्।
इहापि यथा स्यात् अद्य देवदत्तो भुक्त्वा द्विहात् भोक्ता इति उक्तम् अस्यायं भावयत् द्रव्यं कारकम् तच्च देवदत्त रूपम् अद्य द्व्यः अनन्तरम् एकमेव भेद निबंधनो ही मध्य व्यवहारः अतः द्वस्य द्वयोः कारकयोः मध्यवाचकत्वाभावात् सप्तमी पंचम्यौ न प्राप्नुतः परन्तु क्रिया मध्य इति कथने तु भुजि क्रियायाः कालभेदेन भेदात् भुजि क्रिययोः मध्ये द्व्यरूपः कालो भवतीति न दोषः इति वार्तिकस्य आशयः परन्तु शक्तिः कारकम् इति पक्षं समाश्रित्य भगवता पतञ्जलिना क्रिया मध्ये इति वार्तिकं प्रत्याख्यातम् अधिक शब्द योगे सप्तमी पंचम्यौ इष्येते इति इष्टिवचनं वर्तते अधिपूर्वकात् आंग पूर्वकात् च रुह धातुः कर्तरि अर्थे विहितः अक्त प्रत्यय निष्पन्नः अध्यारूढ़ शब्दः अध्यारूढ़ शब्दार्थे वर्तमानस्य अधिक शब्दस्य योगे इति सूत्रे अधिक शब्द योगे सप्तमी पंचम्यौ इष्येते इति इष्टिवचनेन सप्तमी पंचम्यौ विधीयते अत्रार्थे सूत्रद्वय निर्देश रूपं वर्तते यस्मात् अधिकं यस्य च ईश्वरवचनं तत्र सप्तमी इति सूत्रे अधिक शब्द योगे यस्मात् इत्यत्र पंचमी विहिता पाणिनिना यस्मिन् अधिकम् इति सूत्रे अधिक शब्द योगे यत् शब्दात् सप्तमी प्रयुक्ता अतः अधिक शब्द योगे सप्तमी पंचमी च भवतः इति पाणिनि सूत्रमेव प्रमाणम् तेन लोके लोकात् वा अधिको हरिः इति वाक्ये लोक शब्दात् सप्तमी पंचमी च भवतः अध्यारूढ़ शब्दार्थक अधिक शब्द योगे लोक शब्दात् षष्ठी प्राप्ता परंतु सूत्रद्वयस्य ज्ञापकात् सप्तमी पंचमी च विधीयेते तदस्मिन् अधिकम् इति सूत्रे तु लोक समीपाधिकरणे हरिः इति अर्थं स्वीकृत्य उपश्लिष्ट पदम् अध्याहृत्य औपश्लेषिकाधिकरणे सप्तमी विधानं स्वीकृतम् कर्मणि अक्त प्रत्ययान्त अध्यारूढ़ शब्दार्थस्य अधिक शब्दस्य योगे कर्मार्थकस्य उक्तत्वात् प्रथमैव भवति यथा अधिको लोको हरिणा अत्र अधिक शब्द योगे लोक शब्दात् प्रथमा विहिता अस्य सूत्रस्य सारः उपस्थाप्यते अत्र सूत्रे कारकपदेन शक्तिः कारकम् इति पक्षः समाश्रितः सा च शक्तिः क्रियाभेदेन भिन्ना भवति शक्तिपदेन तदाधार कालादिग्रहणम् अत्र सूत्रे स्वरित निर्देशाभावात् यथासंख्य सूत्रं न प्रवर्तते शक्तिः कारकम् इति पक्षम् आश्रित्य क्रिया मध्ये इति वार्तिकं प्रत्याख्यातं पतञ्जलिना अधिक शब्द योगे पंचमी सप्तमी च भवतः
तदनन्तरं नक्षत्रे लुपि च इति सूत्रम् अधुना एतत् सूत्रम् आलोच्यते। उपक्रमः नक्षत्रे लुपि च इति विधिसूत्रम् अधिकरणे सप्तमी विभक्ति विधीयते, परन्तु विकल्पेन सप्तमी विधानाय इदं सूत्रं प्रणीतं प्राणिनिना। अनेन सूत्रेण तृतीया सप्तमी च विधीयते, सूत्रार्थः विविच्यते। नक्षत्रे इति सप्तम्यन्तं पदं च इति अव्ययम्, लुपि सप्तम्यन्तं पदम्, प्रसीतोच्छुकाभ्यां तृतीया च इति सूत्रात् तृतीया इति पदम् अनुवर्तते। साधु निपुणाभ्याम् अर्षायां सप्तमी अप्रत्यय इति सूत्रात् सप्तमी इति अनुवर्तते। सप्तम्यधिकरणे च इति सूत्रात् मंडूकप्लुत्या अधिकरण पदम् अनुवर्तते। लुप् शब्दो अत्र लक्षणया अर्थविशेषबोधकः। लुप् शब्देन लुप्त संज्ञया लुप्त प्रत्ययार्थो लभ्यते। एवंच यत्र नक्षत्रेण युक्तः कालः इति सूत्रेण नक्षत्रवाचि शब्दात् तेन युक्तः कालः इति अर्थे औत्सर्गिकः अणप्रत्ययो भवति। एवंच तस्य अणप्रत्ययस्य लुप् विशेष इति सूत्रेण लुप् विधीयते। तत्रैव नक्षत्रे लुपि च इति सूत्रं प्रवर्तते। अतएव नक्षत्र प्रकृत्यर्थे यो लुप्त संज्ञया लुप्यमानस्य प्रत्ययस्य अर्थः तत्र वर्तमानात् तृतीया सप्तम्यौ स्तः अधिकरणे इति सूत्रार्थः प्रतिपादितः दीक्षितेन। यदा प्रकृतिस्थ शब्दस्य अर्थः नक्षत्रं स्यात् लुप् शब्देन प्रत्ययस्य लोपो भवेत्। एवंच लोपेपि प्रत्ययार्थस्य विद्यमाने अधिकरणे अर्थे नक्षत्रवाची शब्दात् तृतीया विभक्तिः सप्तमी विभक्तिश्च पर्यायेण भवतः। सूत्रस्य उदाहरणं प्रस्तूयते। शारदीय नवरात्र समये सरस्वत्याः विश्रान्तिकालः। तत्र तस्याः आवाहनं पूजनं बलिप्रदानं विसर्जनं च भवति। सः कालः सरस्वती शयन रूपेण लोके प्रसिद्धिं गतः। अतः दीक्षितेन सूत्रस्य अस्य उदाहरणमिदं प्रदत्तम्। तदुक्तं कौमुद्यां मूलेन आवाहयेत् देवीं पूर्वायां च प्रपूजयेत् उत्तरायां बलिं दद्यात् श्रवणेन विसर्जयेत् इति। मूलेन युक्तः कालः श्रवणेन युक्तः कालः इति विग्रहे अणप्रत्यये तस्य लोपे च मूल शब्दस्य श्रवण शब्दस्य च उपपत्तिः भवति। मूल श्रवणयोः नक्षत्रवाचकत्वम् अस्ति। अतः प्रत्ययार्थे वर्तमानात् मूल प्रातिपदिकात् श्रवण प्रातिपदिकात् तृतीया सप्तम्योः विधानं भवति। तेन मूलेन आवाहयेत् देवीं श्रवणेन विसर्जयेत्। एवंच मूले आवाहयेत् देवीं श्रवणे विसर्जयेत् इति वाक्यद्वयम् उपपद्यते। अत्र मूल नक्षत्र युक्तः कालः आवाहनस्य विसर्जनस्य च अधिकरणं भवति। सूत्रे अधिकरण पदानुवर्तनस्य फलम्
अधिकरण पद ग्रहणस्य फलं भवति अद्य पुष्यः इति। यदि सूत्रे अधिकरण पदं नानुवर्तते तर्हि अंतरंगत्वात् प्रातिपदिकार्थे एव स्यात्। प्रातिपदिकार्थे अस्य सूत्रस्य प्रवृत्त्यभावात् अद्य पुष्यः इत्यत्र प्रथमा भवति। सूत्रे नक्षत्र ग्रहणस्य प्रयोजनं विविच्यते। नक्षत्र ग्रहणस्य प्रयोजनं भवति पांचालेषु तिष्ठति। अत्र पंचालेन युक्तः देशः इति विग्रहे अणप्रत्यये जनपदे लुपित सूत्रेण अणप्रत्ययस्य लोपे पंचालपदं निष्पन्नम्। पंचालपदस्य प्रकृत्यर्थस्य नक्षत्रवाचकत्वाभावात् अनेन सूत्रेण तृतीया सप्तमी च न भवतः। अत्र प्रकृत्यर्थः देशवाचकः। पंचालेषु इत्यत्र अधिकरणे सप्तमी एव भवति। सूत्रे लुप्ग्रहणस्य फलं विवेच्यते। अस्य फलं भवति पुष्ये शनिः पुष्णाति मनोरथान् तत्पुष्यं नक्षत्रं। पुष्य शब्दात् अणप्रत्ययो अत्र न विहितः, अतः लुप्त संज्ञया लोपो न जातः। तथा च सूत्रस्य प्रवृत्तिर्न भवति। एवं च अधिकरणे सप्तमी भवति। पुष्य शब्दात् न तु तृतीया। अधुना पाठ्यांशः उपस्थाप्यते। अनेन सूत्रेण तृतीया सप्तम्यौ विधीयेते। अधिकरणे अर्थे नक्षत्रवाचि शब्दात् पर्यायेण तृतीया सप्तमी च भवतः। सूत्रे लुपी पदग्रहणात् पुष्ये शनिः इत्यत्र अस्य सूत्रस्य प्रवृत्तिर्न भवति, अतः तृतीया न स्यात्। पंचालेषु तिष्ठन्ति इत्यत्र नक्षत्रवाचक पदभावात् सूत्रमिदं न प्रवर्तते। अधुना चतुर्थं सूत्रं यत् यस्मात् अधिकं यस्य च ईश्वरवचनं तत्र सप्तमी इति सूत्रम् आधृत्य विचारः प्रस्तूयते। आदौ उपक्रमः। स्वस्वामी भाव संबंधे अधिः अधिरीश्वरे इति सूत्रेण कर्म प्रवचनीय संज्ञो भवति। एवं च उपोधिके च इति सूत्रेण अधिकार्थद्योत्वे उपशब्दस्य कर्म प्रवचनीय संज्ञा विधीयते। कर्म प्रवचनीय संज्ञा विधानस्य किं फलम् इति जिज्ञासायां यस्मात् अधिकं यस्य च ईश्वरवचनं तत्र सप्तमी इति सूत्रं प्रणीतं पाणिनिना। अर्थात् कर्म प्रवचनीय संज्ञायाः फलं भवति सप्तमी रूपं। सूत्रार्थः विविच्यते। ईश्वरस्य वचनं नाम सामर्थ्यम् ईश्वरवचनं। यस्मात् इति पंचम्यन्तं पदम्, अधिकम् इति प्रथमान्तं, यस्य षष्ट्यन्तं पदं, च इति अव्ययम्। ईश्वरवचनं प्रथमान्तं, तत्र इति अव्ययम्, सप्तमीति प्रथमान्तम्। अत्र सूत्रे सप्तपदानि सन्ति। कर्म प्रवचनीय युक्ते द्वितीया इति सूत्रात् कर्म प्रवचनीय युक्ते इति पदम् अनुवर्तते। अत्र कर्म प्रवचनीय युक्ते सप्तमी स्यात् इति सूत्रार्थः प्रदर्शितः। अधिरीश्वरे इति सूत्रस्य ईश्वर शब्दस्य
स्वस्वामी भाव संबंधो अर्थ स्वस्वामी भाव संबंध गम्यमाने अधि इत्यस्य कर्म प्रवचनीय संज्ञा भवति यस्मात् अधिकं यस्य च ईश्वर वचनं तत्र सप्तमी इति सूत्रेण आधिक्य द्योत्योक प्रातिपदिकात् कर्म प्रवचनीय योगे सप्तमी विधीयते स्वस्वामी भावस्य द्योतने प्रभुवाचक प्रातिपदिकात् प्रभुबोधक प्रातिपदिकात् च पर्यायेण सप्तमी भवति सूत्रस्य उदाहरणं प्रस्तूयते उपपरार्धे हरेर् गुणाः इति श्री हरेः परार्धात् अधिकाः गुणाः सन्ति इति अर्थः अन्तिम संख्या परार्धेति उपो अधिके च इति सूत्रेण अधिकार्थे उपशब्दस्य कर्म प्रवचनीय संज्ञा भवति अत्र तु परार्ध शब्देन अधिकस्य विवक्षा कृता अतः उप इत्यस्य कर्म प्रवचनीय संज्ञा भवति कर्म प्रवचनीय संज्ञकस्य उपशब्दस्य योगे परार्ध शब्दात् सप्तमी विभक्तिर्भवति हरि शब्दात् तु संबंधे षष्ठी भवति एतत्तु यस्मात् अधिकम् इत्यस्य उदाहरणम् ऐश्वर्ये तु स्वस्वामिभ्यां पर्यायेण सप्तमी ऐश्वर्य कथने स्ववाचकात् स्वामिवाचकात् च शब्दात् पर्यायेण सप्तमी भवति यस्य च ईश्वरवचनम् इत्यत्र यत् शब्देन स्वस्य पदार्थस्य बोध भवति तस्य स्वामी ईश्वरः यस्य स्वं निर्दिश्यते यस्य स्वस्य ईश्वरः उच्यते इति अपरम् एवं च व्याख्यानभेदेन पर्यायेण विभक्ति भविष्यति अन्यतरस्मात् उत्पन्नया एव सप्तम्या इतरनिष्ठ संबंधस्यापि युक्तत्वात् जुगपत् उभाभ्यां सप्तमी न भवति किंतु पर्यायेन इति तात्पर्यम् अधिभूमि रामः इति उदाहरणं श्रीरामः पृथिव्याः स्वामी इति अर्थः अत्र अधिशब्दः ईश्वरस्य पर्यायवाची भूशब्दः स्ववाचकः तस्य स्वामी श्रीरामः अधिशब्दस्य अधिरीश्वरे इति सूत्रेण कर्म प्रवचनीय संज्ञा भवति अतः यस्मात् अधिकं यस्य च ईश्वरवचनं तत्र सप्तमी इति सूत्रेण स्ववाचकात् भूशब्दात् सप्तमी विभक्तौ भुवि इति रूपं निष्पन्नम् एतत्तु स्ववाचकस्य उदाहरणम् स्वामीवाचके सप्तमी विधानस्य उदाहरणम् अधिरामे भूः इति पृथ्वी श्रीरामस्य अधिकारे वर्तते अत्र अधिशब्दः स्वस्य पर्यायवाची भूशब्दः स्ववाचकः तस्य स्वामी श्रीरामः अधिशब्दस्य अधिरीश्वरे इति सूत्रेण कर्म प्रवचनीय संज्ञा भवति अतः अनेन सूत्रेण रामशब्दात् सप्तमी विधीयते समासपक्षे तु रामाधिना इति प्रयोगः समीचीनः अधिशब्दस्य सौण्डादिगणे पाठो भवति अतः रामे अधि इति विग्रहे सप्तमी सौण्डेहि इति सूत्रेण समासे सुपधातु प्रातिपदिकयोः इति सुपुलुक्की रामाधि इति रूपं निष्पन्नम् ततः असडक्षा इत्यादीना सूत्रेण ख प्रत्यये
आयनेयिनीयः फडखचघां प्रत्ययादीनामिति सूत्रेण खस्य इनादेशे रामाधीन इति पदम निष्पन्नम्। भूशब्दस्य विशेषणत्वात् स्त्रीलिंगे अजाद्यतः टापिति टप् प्रत्यये रामाधीना इति प्रयोगो भवति। अतः रामाधीना भूः इति वाक्यं निष्पन्नं भवति। किन्तु विभक्ति अर्थे अव्ययीभावे तु अधिरामम् इति रूपं स्यात्। अधुना अस्य सूत्रस्य पाठ्यांश उपस्थाप्यते। स्वस्वामी भाव संबंध गम्यमाने अधि इत्यस्य कर्म प्रवचनीय संज्ञा भवति। अधिकार्थे द्योत्वे उपशब्दस्य कर्म प्रवचनीय संज्ञा, कर्म प्रवचनीय योगे सप्तमी विभक्तिर्विधीयते। ऐश्वर्य कथने स्ववाचकात् स्वामीवाचकात् च शब्दात् पर्यायेण सप्तमी भवति। रामे अधि इति विग्रहे समासे स्त्रीत्वे तु रामाधीना इति रूपम्, अव्ययीभाव समासे तु अधिरामम् इति सम्।